ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀ ಮಾತ್ರೇ ನಮಃ. ಓಂ ಏಕಾಗ್ರಚಿತ್ತ ನಿರ್ಧ್ಯಾಯೈ ನಮಃ. ಶ್ರೀಮದ್ದೇವಿ ಭಾಗವತ மகாபுராண மூல பாராயணம் ஸ்கந்தம் 5 அத்தியாயம் 11. ओम नमः चंडिकायै व्यास उवाच इति तस्य वचः श्रुत्वा महिषो मदविह्वलः मन्त्रिवृद्धान् समाहूय राजा वचनमब्रवीत्. राजा उवाच मन्त्रिणः किं च कर्तव्यं विश्रब्धं प्रोतमाचिरम् आगता देवविहिता मायेयं शम्भरीव किं कार्येऽस्मिन् निपुणा यूयमुपायेषु विचक्षणाः समादिषु च कर्तव्यः गोत्रमह्यं ब्रुवन्तु च. मंत्रिण ऊचुः सत्यं सदैव वक्तव्यं प्रियञ्च नृपसत्तम कार्यं हितकरं नूनं विचारे विबुधैः किल. सत्यं च हितकृद्राजन् प्रियं च हितकृद् भवेत्. यतैषदं नृणां लोके ह्यप्रियं लोकनाशनं. सत्यस्य श्रोता मन्ता च दुर्लभ पृथिवीपते वक्तापि दुर्लभ कामं बहवश्चाडुपाशकाः कथं ब्रूमोऽत्र नृपते विचारे गहने द्वेह. शुभं वाप्यशुभं वापि को वेति भुवनत्रये. राजोवाच स्वस्य मध्यनुचारेण ब्रुवन् त्वत्य पृथक् पृथक् येषां हि यादृशो भावः तच्छ्रुत्वा चिन्तयाम्यहं बहूनां मादमाज्ञाय विचार्य च पुनः पुनः यच्छ्रेयस्तद्धि कर्तव्यं कार्यं कार्यविचक्षणैः. व्यास उवाच तस्यैवं वचनं विरूपाक्ष उवाच राजन्नारी पराकीयं सा ब्रूते मदगर्विता विभीषिका मात्रमिदं ज्ञातव्यं वचनं त्वया कोऽपि वेति स्त्रियो वाक्यैः दुरुक्तैरणदुर्मतैः अनृतं वा साहसं चेति जानन्नारी विचेष्टितं जित्वा त्रिभुवनं राजन्नद्य कान्तापयेन वै दीनत्वेऽप्यशो नूनं वीरस्य भुवने भवेत्. तस्मात् याम्यहमोकाकी युद्धाय चण्डिकां प्रति अनिषेतां महाराज निर्भयो भव साम्प्रतं सेनावृतोऽहं गत्वा तां शास्त्रास्त्रैर्विविधैः किल निषूदयामि दुर्मर्षां चण्डिकां चण्डविक्रमां बद्ध्वा सर्पमयैः स्पाशैः. व्यास उवाच विरूपाक्षवस श्रुत्वा दुर्धरो वाक्यमब्रवीत्. सत्यमुक्तं वचो राजन् विरूपाक्षेण धीमता ममापि वचनं श्लक्ष्णं श्रोतव्यं धीमता त्वया. कामादुरैषा सुदती लक्ष्यतेऽप्यनुमानतः भवेत्यवं वित्कामं नायिकारूपगर्विता पीषयित्वा वरारोहा त्वां वशे कर्तुमिच्छति हा वोऽयं मानिनीनां वै तं वेत्ति रसवित्तमः वक्रो तिरेषा कामिन्याः प्रियं प्रतिपरायणं वेत्ति कोऽपि नरः कामं कामशास्त्रविचक्षणः. यदुक्तं नाम बाणैः त्वां वदिष्ये रणमूर्धने हेतुगर्भमिदं वाक्यं ज्ञातव्यं हेतु. पुष्पाञ्जलिमयाश्चान्ये व्याख्यानि वचनानि च का शक्तिरन्यबाणानां प्रेरणे त्वयि पार्थिव तादृशीनां न सा शक्तिः ब्रह्मविष्णुहरादिषु. ययोक्तं नेत्रबाणैः त्वां हनिष्ये मन्दपार्थिवं विपरीतं परिज्ञातं तेन रसविदा किल पादयिष्यामि शय्यायां रणमय्यां पतिं तव विपरीतरतिक्रीटाभाषणं ज्ञेयमेव तत् करिष्ये विगतप्राणं यदुक्तं वचनं तया वीर्यं प्राण इति प्रोक्तं तद्विहीनं न चान्यथा व्यङ्क्याधिक्येन वाक्येन वारयत्युत्तमा नृप तद्वै विचारतो ज्ञेयं रसग्रन्थ. सामदानद्वयं तस्य नान्योपायोस्तु भूपते हृष्टा वा गर्विता वापि वशगा मानिनी भवेत्. तादृशै मधुरै वाक्यैः आनयिष्ये तवान्तिकं किं बहुक्तेन मे राजन् कर्तव्या वशवर्धिने गत्वा मया तु नैवेयं किङ्करीव सदैव ते. व्यासोवाच इत्थं निशम्य तद्वाक्यं
ताम्रतत्त्वविचक्षणः वाच वचनं राजनिशामयमयोदितं हेतुमन्तर्मसहितं रसयुक्तं नयान्वितं नैषा कामादुरा बाला नानुरक्ता विचक्षणा व्यङ्क्यानि नैव वाक्यानि तयोक्तानि तु मानद चित्रमत्र महाबाहो यदेका वरवर्णिनि अष्टादशभुजा नारी न श्रुता न च वीक्षिता केनापि त्रिषु लोकेषु पराक्रमवती शुभा आयुधान्यपि धावन्ति कृतानि बलवन्ति च विपरीतमिदं मन्ये सर्वं कालकृतं नृप स्वप्नानि दुर्निमित्तानि मया दृष्टानि वैनिशि तेन जानाम्यहं नूनं वैशं समुपागतं कृष्णाम्बरधरा नारी रुदती च गृहाङ्गणे दृष्टा स्वप्नेऽप्युषः काले चिन्तितव्यस्ततत्ययः विकृता भक्षिणे राद्रोरुवन्ति गृहे गृहे उत्पादा विविधा राजन् प्रभवन्ति गृहे गृहे तेन जानाम्यहं नूनं कारणं किञ्चिदेव हि यत्त्वां प्रार्थयते बाला युद्धाय नैषास्ति मानुषी नो वा गन्धर्वी न तथासुरी देवै कृतेयं ज्ञातव्या मायामोहकरी विभो कातरत्वं न कर्तव्यं ममैतन्मतमित्यलं कर्तव्यं सर्वदा युद्धं यद्भाव्यं तद्भविष्यति को वेद दैव कर्तव्यं शुभं वाप्यशुभं तथा अवलम्प्य धिया धैर्यं स्थातव्यं वै विचक्षणैः जीवितं मरणं पुसां दैवादीनं नराधिप कोऽपि नैवान्यथा कर्तुं समर्थो भुवनत्रये महिषौवाच गच्छ ताम्रमहाभाग युद्धाय कृतनिश्चयः तामानय वरारोहं जित्वा धर्मेण मानिनीं न भवेत् वशका नारी सङ्ग्रामे यदि सा तव हतव्या वीरत्वमसि सर्वज्ञ कामशास्त्र विशारदः येन केनाप्युपायेन जेतव्या वरवर्णिनी त्वरन् वीरमहाबाहो सैन्येन महता वृतः तत्र गत्वा त्वया ज्ञेय विचार्य च पुनः पुनः किमर्थमागता चेयं ज्ञातव्यं तद्धि कारणं कामात्वा वैरभावाच माया कश्येयमिच्युत आदौ तन्निश्चयं कृत्वा ज्ञातव्यं तच्चिकीर्षितं पश्चात् युद्धं प्रकर्तव्यं यदा योग्यं तत् यथा फलं कातरत्वं न कर्तव्यं निर्दयत्वं तथा न च यादृशं हि मनस्तस्याः कर्तव्यं तादृशं त्वया व्यासोवाच इति तद्भाषितं श्रुत्वा ताम्रकालवशं गतः निर्गत गच्छन्मार्गे दुरात्मासौ शकुनान् वीक्ष्य दारुणान् विस्मयं च भयं प्राप यममार्गप्रदर्शकान् स गत्वा तां समालोक्य देवीं सिंहोपरि स्थितां स्तूयमानां सुरैः सर्वैः सर्वायुधविभूषितां तामुवाच विनीतः सन् वाक्यं मधुरया गिरा सोमभावं समाश्रित्य विनयावनतस्थितः देवी दैत्येश्वरशृङ्गी त्वद्रूपगुणमोहितः स्पृहां करोति महिषः तत्पाणिग्रहणाय च भावं कुरु विशालाक्षी तस्मिन्नमरदुर्जये पतिं तं प्राप्य मृद्वङ्गिं नन्दने विहराद्भुते सर्वाङ्गसुन्दरं देहं प्राप्य सर्वं सुखास्पदं सुखं सर्वात् करबोर्किमर्थं ते गृहीतान् आयुधान्यलं पुष्पगन्धुकयोग्यास्ते कराकमलकोमलाः पृचापे विद्यमानेऽपि धनुषा किं प्रयोजनं कटाक्षा विशिखा सन्धि किं बाणे निष्प्रयोजनैः संसारे दुःखदं युद्धं न कर्तव्यं विजानता लोपासक्ता प्रकुर्वन्ति सङ्ग्रामश्च परस्परं पुष्पैरपि न योद्धव्यं किं पुनर्निशितैः शरैः वेदनं निजगात्राणां कस्य जायते मुदे तस्मात् त्वमपि तन्वङ्गी प्रसादं कर्तुमर्हसि भर्तारं भज मे नाथं देवदानवपूजितं स तेऽत्र वाञ्छितं सर्वं करिष्यति मनोरथं त्वं पट्टमहिषीराज्ञः वचनं कुरु मे देवी प्राप्स्यसे सुखमुत्तमं सङ्ग्रामे जयसन्देहः कष्टं प्राप्य न संशयः जानासि राजनीतिं त्वं यतावद्वरवर्णिनि पुङ्क्ष्व राज्यसुखं पूर्णं वर्षाणामायुधायुधं पुत्रस्ते भविता कान्तः सोऽपि राजा भविष्यति यौवने क्रीडयित्वान्ते वार्ता
तख्ये सुखमाप्स्यसि इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां पंचमस्कन्धे ताम्रकृतं देवीं प्रतिविश्रंसनवचनवर्णनं नाम एकादशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।